सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्नराजो विनायकः धूमकेतुर्गणाध्यक्षः फालचन्द्रो गजाननः वक्रतुण्डः शूर्पकर्णो हेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानां एकदन्तमुपास्महे। उच्छिष्टगणपतिस्तोत्रम्। देव्योवाच नमामि देवं सकलार्थतं सुवर्णवर्णं भुजगोपवीतं गजाननं भास्करमेकदन्तं लम्बोदरं वारिभवासनं च केयूरिणं हारकिरीटजुष्टं चतुर्भुजं पाशवराभयानि श्रुणिं च हस्तं गणपन्त्रिनेत्रं सचामरस्त्रीयुगलेन युक्तं षडक्षरात्मानमनल्पभूषं मुनीश्वरैर्भार्गवपूर्वकैश्च संसेवितं देवमनाथकल्पं रूपं मनोज्ञं शरणं प्रपद्ये। वेदान्तवेद्यं जगतामधीशं देवादिवन्द्यं सुकृतैकगम्यं स्तम्भे रमास्यं ननु चन्द्रचूडं विनायकं तं शरणं प्रपद्ये। भवाक्यदावानलदह्यमानं भक्तं स्वकीयं परिषिञ्चते यः गण्डश्रुताम्भोभिरनन्यतुल्यं वन्दे गणेशं च तमोरिनेत्रं शिवस्य मौलावलोक्य चन्द्रं सुषुण्डया मुक्ततया स्वकीयं भग्नं विषाणं परिभाव्य चित्ते आकृष्टचन्द्रो गणपोऽवतान्नः पितुर्जटाजूटतटे सदैव भागीरथी तत्र कुतूहलेन विहर्तुकामः समहीत्रपुत्र्या निवारितः पातु सदा गजास्यः लम्बोदरो देवकुमारसङ्घैः क्रीडन् कुमारं जितवान् निजेन करेण चोत्तोल्य ननर्तरम्यं दन्तावलास्यो भयतः सपायात् आगत्य योच्चैर्हरिणाभिपद्मं ददर्श तत्राशु करेण तच्च उत्तर्तुमिच्छन् विधिवादवाक्यं मुमोच भूत्वा चतुरो गणेशः निरन्तरं संस्कृतदानपठ्ये लग्नां तु गुञ्जद्भ्रमरावलीं वै तं श्रोत्रतालैरपसारयन्तं स्मरेद्गजास्यं निजहृत्सरोजे विश्वेशमौली स्थितजत्नुकन्या जलं गृहीत्वा निजपुष्करेण हरं सलीलं पितरं स्वकीयं प्रपूजयन् हस्तिमुखः सपायात् स्तम्भे रमास्यं घस्रुणाङ्गरागं सिन्दूरपूरारुणकान्तकुम्भं
कुचन्दनाश्लिष्टकरं गणेशं ध्यायेत् स्वचित्ते सकलेशदं तं स भीष्ममातुर्निजपुष्करेण जलं समादाय कुचौ स्वमातुः प्रक्षालयामास षडास्य पीतौ स्वार्थं मुदेसौ कलभाननोऽस्तु सिञ्चामनागं शिशुभावमाप्तं केनापि सत्कारणतो धरित्र्यां वक्तारमाद्यं नियमादिकानां लोकैकवन्द्यं प्रणमामि विज्ञम् आलिङ्गितं चारुरुचा मृगाक्ष्या सम्भोगलोलं मदविह्वलाङ्गं विघ्नौघविध्वंसनसक्तमेकं नमामि कान्तं द्विरदाननं तं हेरम्बवुद्यत्र विकोटिकान्तः पञ्चाननेनापि विचुम्बितास्यः मुनीन् सुरान् भक्तजनाश्च सर्वान् स पातुरथ्यासु सदा गजास्यः द्वैपायनोक्तानि स निश्चयेन स्वदन्तकोट्या निखिलं लिखित्वा दन्तं पुराणं शुभमिन्दुमौली स्तपोभिरुग्रं मनसा स्मरामि क्रीडातटान्ते जलधाविभास्ये वेलाजले लम्बपतिः प्रभीतः विचिन्त्य कस्येति सुरास्तदातं विश्वेश्वरं वाग्भिरभिष्टुवन्ति वाचां निमित्तं स निमित्तमाद्यं पदं त्रिलोक्यामददत्सुन्तीना सर्वैश्च वन्द्यं न च तस्य वन्द्यः स्थानोः परं रूपमसौ सपायात् इमां स्तुतिं यः पठतीह भक्त्या समाहितप्रीतिरतीव शुद्धः संसेव्यते चेन्दिरया नितान्तं दारिद्र्यसङ्घं स विदारयेन्नः। సంకటనాశన గణేశ స్తోత్రం. నారద ఉవాచ ప్రణమ్య శిరసా దేవం గౌరీపుత్రం వినాయకం భక్త్యా వ్యాసః స్మరేన్నిత్యం ఆయుష్కామార్థసిద్ధయే ప్రథమం వక్రతుండం చ ఏకదంతం ద్వితీయకం తృతీయం కృష్ణపింగాక్షం గజవక్త్రం చతుర్థకం లంబోదరం పంచమం చ షష్టం వికటమేవ చ సప్తమం విఘ్నరాజం చ ధూమ్రవర్ణం తథాష్టకం నవమం బాలచంద్రం చ దశమం తు వినాయకం ఏకాదశం గణపతిం ద్వాదశం తు గజాననం ద్వాదశైతాని నామాని త్రిసంధ్యం యః పఠేన్నరః న చ విఘ్నభయం తస్య సర్వసిద్ధికరం పరం విద్యార్థీ లభతే విద్యాం ధనార్థీ లభతే ధనం పుత్రార్థీ లభతే పుత్రాన్ మోక్షార్థీ లభతే గతిం జపేద్గణపతిస్తోత్రం షడ్భిర్మాసైః ఫలం లభేత్ సంవత్సరేణ సిద్ధిం చ లభతే నాత్ర సంశయః అష్టానాం బ్రాహ్మణానాం చ లిఖిత్వా యః సమర్పయేత్ తస్య విద్యా భవేత్ సర్వా గణేశస్య ప్రసాదతః. శ్రీ మహాగణపతి నవార్ణ వేదపాదస్తవః. శ్రీకంఠతనయ శ్రీసశ్రీకర శ్రీదళార్చిత శ్రీవినాయక సర్వేశ శ్రియం వాసయ మే కులే గజానన గణాధీశ ద్విజరాజ విభూషిత భజే త్వాం సచ్చిదానంద బ్రహ్మణాం బ్రహ్మణస్పతే నషష్టవాచ్యనాశాయ రోగాటవికుఠారిణే घृणापालितलोकाय वनानां पतये नमः धियं प्रयच्छते तुभ्यं ईप्सितार्थप्रदायिने दीप्तभूषणभूषाय दिशां च पतये नमः पञ्चब्रह्मस्वरूपाय पञ्चपातकहारिणे पञ्चतत्त्वात्मने तुभ्यं पशूनां पतये नमः तटित्कोटिप्रतीकासतनवे विश्वसाक्षिणे तपस्विध्यायिने तुभ्यं सेनानिभ्यश्च वो नमः ये भजन्त्यक्षरं त्वां ते प्राप्नुवन्त्यक्षरात्मतां नैकरूपाय महते मुष्णतां पतये नमः नगजावरपुत्राय सुरराजार्चिताय च सुगुणाय नमस्तुभ्यं सुमृडीकाय मीढुषे महापातकसङ्घातमहारणभयापः
त्वदीयकृपया देवा सर्वानवयजामहे नवार्णरत्ननिगमपादसम्पुटितां स्तुतिं भक्त्या पठन्ति ये तेषां तुष्टो भवगणाधिप। अष्टोत्तरशतनामावली। ॐ गजाननाय नमः। ॐ गणाध्यक्षाय नमः। ॐ विघ्नराजाय नमः। ॐ विनायकाय नमः। ॐ द्वैमातुराय नमः। ॐ द्विमुखाय नमः। ॐ प्रमुखाय नमः। ॐ सुमुखाय नमः। ॐ कृतिने नमः। ॐ सुप्रदीप्ताय नमः। ॐ सुकनिधये नमः। ॐ सुराध्यक्षाय नमः। ॐ सुरारिज्ञाय नमः। ॐ महागणपतये नमः। ॐ मान्याय नमः। ॐ महाकालाय नमः। ॐ महाबलाय नमः। ॐ हेरम्बाय नमः। ॐ लम्बजठराय नमः। ॐ ह्रस्वग्रीवाय नमः। ॐ महोदराय नमः। ॐ मदोत्कटाय नमः। ॐ महावीराय नमः। ॐ मन्त्रिणे नमः। ॐ मङ्गलस्वराय नमः। ॐ प्रमदाय नमः। ॐ प्रथमाय नमः। ॐ प्राज्ञाय नमः। ॐ विघ्नकर्त्रे नमः। ॐ विघ्नहन्त्रे नमः। ॐ विश्वनेत्रे नमः। ॐ विराट्पतये नमः। ॐ श्रीपतये नमः। ॐ वाक्पतये नमः। ॐ शृङ्गारिणे नमः। ॐ आश्रितवत्सलाय नमः। ॐ शिवप्रियाय नमः। ॐ शीघ्रकारिणे नमः। ॐ शाश्वताय नमः। ॐ बलाय नमः। ॐ बलोत्थिताय नमः। ॐ भवात्मजाय नमः। ॐ पुराणपुरुषाय नमः। ॐ पूष्णे नमः। ॐ पुष्करोक्षिप्तवारिणे नमः। ॐ अग्रगण्याय नमः। ॐ अग्रपूज्याय नमः। ॐ अग्रगामिने नमः। ॐ मन्त्रकृते नमः। ॐ शामीकरप्रभाय नमः। ॐ सर्वाय नमः। ॐ सर्वोपास्याय नमः। ॐ सर्वकर्त्रे नमः। ॐ सर्वनेत्रे नमः। ॐ सर्वसिद्धिप्रदाय नमः। ॐ सर्वसिद्धये नमः। ॐ पञ्चहस्ताय नमः। ॐ पार्वतीनन्दनाय नमः। ॐ प्रभवे नमः। ॐ कुमारगुरवे नमः। ॐ अक्षोभ्याय नमः। ॐ कुञ्जरासुरभञ्जनाय नमः। ॐ प्रमोदाय नमः। ॐ मोदकप्रियाय नमः। ॐ कान्तिमते नमः। ॐ द्युतिमते नमः। ॐ कामिने नमः। ॐ कपीर्दवनप्रियाय नमः। ॐ ब्रह्मचारिणे नमः। ॐ ब्रह्मरूपिणे नमः। ॐ ब्रह्मविद्यादिदानभुवे नमः।
ॐ जिह्नवे नमः ॐ विष्णुप्रियाय नमः ॐ भक्तिजीविताय नमः ॐ जितमन्मधाय नमः ॐ ऐश्वर्यकारणाय नमः ॐ ज्यायसे नमः ॐ यक्षकिन्नरसेविताय नमः ॐ गङ्गासुताय नमः ॐ गणाधीशाय नमः ॐ गम्भीरनिनदाय नमः ॐ वटवे नमः ॐ अभीष्टवरदायिने नमः ॐ ज्योतिषे नमः ॐ भक्तनिधये नमः ॐ भावगम्याय नमः ॐ मङ्गलप्रदाय नमः ॐ अव्यक्ताय नमः ॐ अप्राकृतपराक्रमाय नमः ॐ सत्यधर्मिणे नमः ॐ सखये नमः ॐ सरसाम्बुनिधये नमः ॐ महेशाय नमः ॐ दिव्याङ्गाय नमः ॐ मणिकिङ्किणी मेखलाय नमः ॐ समस्तदेवतामूर्तये नमः ॐ सहिष्णवे नमः ॐ सततोत्थिताय नमः ॐ विघातकारिणे नमः ॐ विश्वदृशे नमः ॐ विश्वरक्षाकृते नमः ॐ कल्याणगुरवे नमः ॐ उन्मत्तवेषाय नमः ॐ अपराजिते नमः ॐ समस्तजगदाधाराय नमः ॐ सर्वैश्वर्यप्रदाय नमः ॐ आक्रान्तचिदचिद्भ्रभवे नमः ॐ श्रीविघ्नेश्वराय नमः।